वृक्षकरकुपुण्यं कवोचं सर्वदायपि इदं रहस्यं विप्रज्य भक्तातमयोदितं पदोमेकं न गच्छेत्तु यदिच्छति भवतमनः कवोचेनावृतोनित्यां यत्र यत्रैव गच्छति तत्र तत्रार्थलभस्य विजयं सर्वकालिकः यं यं चिन्तयते कामं सन्तं प्रपन्नोति निश्चितं परोमैश्वर्यमतुलं तत्पश्वादे भूतले पुनः निर्भयो जयते मर्तं संग्रामस्य पराजितः त्रैलोक्यतो भवति भुज्यं कवोचेन पितो पुनः इदं दिव्यं कवचं देवनानपि दुर्लभं यो पठेत् प्रयतो नित्यं स्त्री सन्धं शुद्धेन्दितः देवी कला भवेतस्य त्रैलोक्यच पराजितः जीवेत् वर्षशतं समग्रपमृत्यु विवर्जितः नश्यन्ति वधय सर्वे लूतविस्फुटगद्धयो स्थावरं जङ्गमं चैव कृत्रिमं चैव यद्विषम् अभिचारिणी सर्वाणि मन्त्रयन्त्राणि भूतले भुजारकृशरस्यैव कुलेशर्यपदेशिकां सहोजा कुलजमाला नाकिनिशकिनिस्तदाम् अन्तरिक्षचरघोरा नाकिनिस्य महावरा भूतो गृहो पिता पिशाचस्य यक्षगन्धर्वराक्षसात् ब्रह्मराक्षसो वेदला कृष्मण्डभैरवदया नश्यन्ति दर्शनत्वस्य कवचेनावृतो हि यत् मनन्नोति भवेद्भक्तस्तेजो विद्धि परा भवेत् यशो विद्धिं भवेत् शान्तिं विद्धिं च जायते तस्मात् जपते सदा भक्त्वां कवोचं कवोनाकमदङ्गपुरे जपेति सप्तशतके चण्डीं पितात् कवचं पुराण निर्विघ्नेन भवेत् सिद्धिश्चण्डी जपो समद्भवं यवोतु भुवमण्डलं दत्ति सशैलवनकारुणम् आपतिष्ठन्ति मेदिन्यां सन्तोति पुत्रपुत्रिकी विहान्ते परमस्त्वाणं सुरैरोपि सुदुर्लभं प्रपन्नोति पुरुषो नित्यं महामाया प्रसादतो तत्र गच्छति गतासौ पूर्णश्चोगमणं लभोते परमस्त्वाणं शिवेन समतं भुजे शिवेन समतं व्रजे ॐ मनचण्डिकाय नमः सर्वमङ्गलं होगा आगे